শ্রীনুবৎসে আহাফল যা পঠতি সত্ত স্লব মৃত্যুবৈরী অত না কিভে পুত্রিপুৎসবনঙ্গি দৌওয় विभ्रवक्ता श्रुतं यदि वेतवत्सा जीववत्सा सनमासं श्रवणं यदि नौकायां सङ्कटयुद्धे पठनाजयमाप्नुवात् लिखितास्थापयद्गृहे नागरिचौरोभयं कुञ्चित् राजस्थनजैनित्यं प्रसन्ना सर्वधीमुता वैपुण्ठे सर्वमङ्गला इन्द्राणी अमरवत्ता ओम्बीका गुरु च मणिदीवे लङ्कयां भद्रुकालिका रामेश्वरि शतवन्दे विमला पुरुषत्वमे विरजाविड्रदेशे च कामाखानिलवृते कालिका बहुमशी च अजर्भायां महेश्वरी वरनः सा अन्नमुनि जकत्ताय निताय महमाया मथुरायम् महेश्वरि उदातम् सर्वभूतनम् भलातम् सर्वस्व च नौमि सुलभक्षस्य कृष्णौ सैतादृशि परा दक्षस्वीतदिनि दुग्मविनाशिनि राम

न देवी परमेश्वरी वीसा लक्ष्मी महामाया कौ कुमारि संकिनि सिवा चप क्री जयदात्री च प्रिया दुर्गा जयंता च भद्रकाली महोरी नारसिंह च वाराही सिद्धिदात्री सुखप्रदा भयंकरी महारुद्रि महावैम्पर्यासी इति ब्रह्म जाप